जोषसे मा वर्धन्तु वां गिरः युनैर्वाजेभिरागतम् पाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे अपानश्च मे व्यानश्च मे असुश्च मे चित्तम् च महाधीतम् च मे वाच्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च मा ओजश्च मे सहश्च मा आयुश्च मे जरा च मा आत्मा च मे धनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे अस्थानि च मे परोपुंषि च मे शरीराणि च मे ज्येष्ठ्यम् च मा आधिपत्यम् च मे मन्युश्च मे भामश्च मे अमश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वृत्तम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे द्विषिश्च मे कृ